आदित्यद्वादशनाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथम नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथम नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथम नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथम नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथम नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथम नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिच्छ्वच्छ। अष्टमं तु विभावसुः। नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः। नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः। नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः। नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः। नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिच्छ्वच्छ अष्टमं तु विभावसुः। नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। इति आदित्यद्वादशनामस्तोत्रं समाप्तम्।